देवानां गुरुगंधारवं दुःखदेवताह्वानलाञ्छनं गंधानादं कृत्वा अयं गंधानादं कृत्वा ओम अयं मुहूर्तस्य मुहूर्तस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता वलसिद्धिरस्तु यश्यवानां रूपाभ्यां या देवी सर्वमङ्गला तयो संस्कृतनापुंसां सर्वतो जयमङ्गलं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुदृढं तदेव ताराबलचन्द्रबलं तदेव विद्याबलं धैर्यबलं तदेव लक्ष्मीर्देवं स्मरामि यत्र योगीश्वर कृष्णो यत्र वार्धोदनर्तरः तत्र श्रीर्विजयर्वदे ध्रुवाणि धर्मधर्मम हृदे सकल कल्याणवादिनं यत्र जायते पुरुषस्तम नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषामृतिष्ठो भगवान् मङ्गलायतनं वरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्दे वर्ष्याम हृदयस्थो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सिटी पुरंदराभ्यां नमः अरुन्धति वसिष्ठाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः शुभमस्तु आचम्यः प्रचोदयात् वमापोज्योतिर्समृतं ब्रह्मभूर्भुवस्सुवरं नमस्कारं చేసుకుంటూ మమ అనుకోండి మమ యజమాన సువార్త సమస్త దుర్భిక్షేద్వారా పరమేశ్వరముద్దిశ్య పరమేశ్వర ప్రీత్యర్థం शुभाभ्यां शुभे शोभने अभ्युदय मुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य आद्य ब्रह्मणः द्विवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे वरदवर्षे वरदखण्डे मेरोः दक्षिणदिग्भागे श्रीदेवस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे सांगसपरिवार समेत भ्रमरान्भा सहित चन्नमल्लेश्वर स्वामी देवालये नंदीश्वर स्वामी देवता सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभुः षष्ठी संवत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्मऋतवे ज्येष्ठमासे कृष्णपक्षे त्रयोदश्यायां वासरः वासरस्तु सौम्यवासरत्तायां शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मङ्गलविशेषणः विशिष्टायां शुभतिथौ श्रीमान् द्रुपदः गोत्रोद्भवस्य नामदेश अश्वदेवदेवस्य गणितानिकविद्यावतारस्य आदिमध्यान्तरहितसाधुरोदानिकभुवनादितस्य विशुभपल्लिपुरनिवासस्य श्री ब्रह्मराम्भासति जन्मल्लेश्वर स्वामी देवता పరిపూర్ణ అనుగ్రహం అందరూ కూడా నమస్కారం చేసుకుంటూ గోత్రం చెప్పుకొని మీ భర్త పేరు మీ పేర్లు చెప్పుకొని మీ పిల్లల పేర్లు ఎవరి పేర్లు చెప్పుకోవాలనుకుంటే వాళ్ళ పేర్లు చెప్పుకోండి. అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభి వృత్యర్థం ధర్మార్థ కామమోక్ష चतुर्विध फल पुरुषार्थ स्थित्यर्थं मम सह कुटुंबानां जन्म जातकरीत्या जन्म राशि वशातु नाम राशि वशातु जन्म लग्न वशातु नाम लग्न वशातु गोचार वशातु गोचार लग्न वशातु ये ये ग्रहाः अरिष्ट स्थानेषु स्थिताः स्थैः क्रियमाण करिष्यमाण वर्तमान वर्तिष्यमान सूचित आगामिक स्थिति द्वारा शुभ एकादश फल प्राप्त्यर्थं मम सह कुटुंबानां आविच्छादि नवग्रह देवता अनुग्रह प्रसादेन सूर्यग्रह आत्मपीडोप चंद्रग्रह मनःपीडोप कुजग्रह ऋण रोग पीडोप बुधग्रह बुद्धिपीडोप गुरुग्रह पुत्रपीडोप शुक्रग्रह कलत्रपीडोप शनैश्चरग्रह प्राणपीडोप राहुग्रह नेत्रपीडोप केतुगण ज्ञानपीडोप शांति द्वारा शुभ फल अवाप्यर्थं
मम व्यापार व्यवसाय उद्योगेषु सर्व दुष्टग्रह दोष परिहार द्वारा व्यापार उद्योग विद्या अभिवृद्धि द्वारा मम गृहे स्थिरलक्ष्मी नित्यनिवास स्थित्यर्थं मम गृहे व्यापार स्थले सर्व दृष्टिदोष नरघोष बंधुघोष मित्रघोष अधिकारघोष अनधिकारघोष निवारण द्वारा शुभ फल अवाप्यर्थं नंदीश्वर देवता परिपूर्ण अनुग्रह प्रसादेन श्री भ्रमरांब सहित चन्नमल्लेश्वर स्वामी देवता अनुग्रह प्रसाद स्थित्यर्थं संभवित द्रव्यैः ఎవరమ్మ గంటలు పడుతున్నారు ద్రవ్యైః సంభవిత ఉపచారైః యథాశక్తి కల్పోక్త ప్రకారేణ నందీశ్వర దేవతాభ్యం నమః పంచామృత సహిత వివిధ ఫల రస అభిషేకాని చ అహం కరిష్యే. నమస్కారం చేసుకుని ఒక్కసారి మీ మనసులో కోరిక చెప్పుకోండి. शेषधिमते जनमस्ति श्रेषवेचाविधिने जनमस्वाध्याय सुधर्मणे जनमस्तुत्याय च प्रत्याय जनमः कात्याय च नमः सूर्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः सूर्याय च वत्याय च नमो पश्याय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च सत्याय च नमो मात्याय च वास्तव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शिन्दाय च पशुपतये उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हरिते च हरिते च नमो हरितेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च शिवधराय च नमस्तीर्थ्याय च सूर्याय च नमः भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आर्याय च लार्याय च नमः शक्त्याय च नमस्ते गत्याय च प्रवाह्याय च नमः इरण्याय च प्रमथ्याय च नमः किंशिलाय च क्षयणाय च नमः कपतिरे च पुलस्तये च नमो गोष्ठ्याय च कित्याय च नमस्तल्याय च गेत्याय च नमः काट्याय च प्रेषाय च नमो नय्याय च वेश्याय च नमः नगस्याय च नमः शिष्याय च हरित्याय च नमो रोग्याय च रस्याय च सूर्याय च नमः पर्याय च वर्णशत्याय च नमो भगवानाय च विघ्नते च नमः आत्मते च प्रक्षितते च नमो अखिलेभ्यो देवानामुद्रयेभ्यो नमो विच्छिन्नकेभ्यो नमो विचिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः आनिर्वकेभ्यः द्रामे गन्धदस्पदे निर्गन्धीनलोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनामतो याते पुत्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया मौढजीवसे इमां रुद्राय नवसे कपर्दिने क्षयवीराय प्रभरामहे मतिं यथा चतुष्पदे विश्वं पुष्करग्रामे अस्मिन्ननादं मृडानो रुद्रोतनो मयस्तु क्षयवीराय नमसा विधेमते यच्छञ्चयोशमराय चेवितात्रस्यामनवद्रप्रणीकौ मानो महान्तमुत्तमं भगवानं शङ्खमुदमानं क्षितितं मानो मधे पितरं मातरं प्रियामानसो विकलवेशः मानसोके तनये मानाय शिवानो दोषमानो अन्तेक्षवेशः वीरात्मानो प्रभावितो धेर्हविष्मन्तो नमसा विधेमते आराते भूतमो जग्ने क्षयत्रीराय नमस्मेते अस्तु रक्षानो अतिदेव ब्रूहिदासन शर्म यच्छद्विवरः सुहेशुनं प्रसदयुवानं दुर्गन्नभीमुपहत्मुग्रं मृडादिद्रे रुद्रस्तवानो अन्यते अस्मद्विवपत्रसेनाः परिणो रुद्रशेतिरुणग्निपरिद्रेशस्य दुर्गन्धभायोः अवस्थिरा भवद्भ्यस्तमश्वमेकभस्तोकायतयायुतया नीरुत्तमशिवनमशिवोदस्मनाभवा रमे मुखाय धर्मिधाय समानाय रत्नाकं
यास्ते सहस्रमुपेतयोर्नमस्मन्निवमन्ताः सहस्राणि सहस्राणोस्तमहेतयः तासामीशानो भगवः प्राचीनावताब्धि सहस्राणि सहस्रशो ये पुराधूम्याः तेषां सहस्रयोजने वदन्तामसि अस्मिन्महत्यन्नवेनेस्तरिक्षे भवाधि नीलग्रीवाः शर्वाः क्षमाचराः नीलग्रीवा श्रीकण्ठा योगपुत्राः सत्पिञ्जरा नीलग्रीवा विरोहिताः ये भूतानामधिपत्योषिकाशकवर्तिनः ये पथाप्रतिरक्षयन्तीलपुत्राय वृषः ये तीर्थानि प्रचलन्ति सुतापन्तो विषज्ञनः ये एतावन्तश्च भूयानुं सक्षदिशो येषां सहस्रयोजने धस्मानि नन्मसि नमो रुद्रेभ्यो ये पृथिव्याग्ये ये तरिक्षे ये दिव्येषामन्नवासो दशमशवस्तेभ्यो दश प्राचे दश दश प्रतीचे दशोदीचे दशोद्वास्तेभ्यो नमस्ते नो प्रणयन्तु देयं विष्णो यच्चमोद्वेष्टितं भोजं हे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुयवोषधीषु यो रुद्रो विश्वाभुवनाविवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्य सुहद्वायो विश्वस्य चैवेशस्य यक्ष्वाहेसौ मनसाय रुद्रन्नमो देवमसुरन्दस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेदो शिवाभिवंशनः ये ते सहस्रमहिमृत्यो मर्याय हन्तवे सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्नाशिवो सदोषसेवा बद्धन्तु भाङ्गिरः दुर्नैर्वाजे विरागतम् वाचश्च मे प्रसवश्च मे प्रेयश्च मे प्रतिश्च मे जीविश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे दितिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे भानश्च मे व्यानश्च मे चित्तञ्च महाभीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे कक्षश्च मे बलञ्च महोजश्च मे आयुश्च मे जराच मे आत्मा च मे तनुश्च मे शर्मच मे वर्मच मे कानि च मे स्थानि च मे परोमुखि च मे शरीराणि च मे जैत्यञ्च महाधिपत्यञ्च मे मन्युश्च मे भागश्च मे भच्च मे भच्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुरा च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसश्च मे कृतिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे सौतञ्च मे सुकृतञ्च मे विद्यञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यञ्च मे सुगञ्च मे सुपदञ्च मरुद्धञ्च मर्धिश्च मे कृप्तञ्च मे कृप्यश्च मे मधुश्च मे सुमधिश्च मे षच्च मे वयश्च मे प्रियश्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रश्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे कर्ताच मे क्षेमश्च मे वृद्धिश्च मे विश्वञ्च मे महश्च मे सर्वश्च मे ज्ञात्रञ्च मे सूश्च मे भृतुश्च मे क्षीरञ्च मे वयश्च वृदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुष्मञ्च मे मित्रञ्च मे हयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे सुमृता च मे हयश्च मे वसश्च मे वृदञ्च मे मरुच मे सप्यश्च मे सपीदिश्च मे वृद्धिश्च मे पुष्टिश्च मे दैत्रञ्च महोद्विग्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षीश्च मे पूयवाच्च मे नञ्च मे शुच्च मे विहयश्च मे यवाच्च आशाश्च मे तिलाश्च मे मुद्दाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा
सर्वसम्पदे सर्वरापदये नमः नमः सहमानाय व्याधिनां पदये नमो नमः तपभाय निषङ्गिने स्तेनानां पदये नमो नमो निषङ्गिने श्रीमते तस्कराणां पदये नमो नमो वच्चते परिवच्चते स्तायूनां पदये नमो नमो विचेरवे परिचराय नमो नमः सुकाभ्यो विधातुं सर्भ्यो विश्वनां पदये नमो नमो सिमभ्यो रक्तञ्चलभ्यः प्रवृत्तानां नमः पुष्टिशिने गिरिचराय पुरुषाणां पदये नमो नमः इषुभ्यो धन्वाभ्यश्च नमो नमः आदर्भाने प्रतिदधानेभ्यश्च नमो नमः आयच्छभ्यो दुर्जभ्यश्च नमो नमो स्यभ्यो विद्यभ्यश्च आसीनेभ्यश्च यानेभ्यश्च नमो नमः स्वभ्यो जाग्रद्भ्यश्च नमो नमः स्तिष्ठभ्यो धावद्भ्यश्च नमो सभाभ्यः सभापतिभ्यश्च नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च नमः व्याधिभ्यो विभ्यश्च नमो नमः उन्नाभ्यश्च नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च नमो नमो व्राजेभ्यो व्राजपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमो अक्षुल्लकेभ्यश्च नमो नमः रथिभ्यो रथेभ्यश्च नमो नमो रथेभ्यो रथपतिभ्यश्च नमो सेनाभ्यः सेनाभ्यश्च नमो नमः क्षत्रुभ्यः सङ्ग्रहीतुभ्यश्च नमो नमः नमो नमः क्वारेभ्यः कर्मारेभ्यश्च नमो नमः पुण्यश्रेभ्यो निषादेभ्यश्च नमो नमः इषुभ्यो नमो नमो मृगेभ्यश्वरेभ्यश्च नमो नमः श्वभ्यश्वरेभ्यश्च नमः नमो भवाय च रुद्राय च नमः शिवाय च पशुपतये च नमो नीलकण्ठाय च शतधन्वने च नमो विदिशाय च शिवविष्टाय च नमो नीडुष्टमाय च शुभदे च नमो रसाय च वामनाय च नमो वर्षीयसे च नमो बुद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शीघ्रियाय च नमः कामस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आर्षेणाय च आशुरदाय च नमः शूरविन्दवे च नमो वर्मिने च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च बुद्ध्याय च अनन्याय च नमो दृष्टवे च प्रमुषाय च नमो दूताय च प्रयुताय च नमो शुभदे च नमः तीक्ष्णे च वेक्षायुषे च नमः स्वायुधाय च धन्वने च नमः सुपद्याय च नमः काट्याय च नीप्याय च नमः सोत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः वट्याय च नमो वर्ष्याय तप्याय च नमो वात्याय च रेष्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अर्णाय च नमः शिखाय च पशुपतये च नमः मुराय च भीमाय च नमो अग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तुत्याय च कोल्याय च नमः भार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः धार्याय च नमः षष्ट्याय च वेण्याय च नमः सिगत्याय च पत्याय च नमः किंशिलाय च क्षयनाय च नमः कपर्दिने च पुरस्तये च नमो गोष्ठ्याय च विद्याय च नमः स्तल्प्याय च नेह्याय च नमः काट्याय च नमो मोहतयाय च निवेश्याय च नमः पांसव्याय च दुस्याय च नमः शुष्याय च हत्याय च नमो लोक्याय कप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च प्रसव्याय च नमो गुणमानाय च अभिनवे नमः देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचित्पत्तेभ्यो नमः आनिर्हरेभ्यो पद्येभ्यः ग्रामे अन्धलस्पदे दरिद्रमीनलोहिता येषां पुरुषाणां येषां पशूनामाभेर्नालोको येषां किञ्चनामतु यागे रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया जीवसे इमां रुद्राय तमसे कपर्दिने क्षयस्पीताय प्रभलामहे मतिम् यथा शमसद्रुपदे चतुष्पदे विश्वपुष्टग्रामे अस्मिन्नानो द्रोतनो मयस्तु दीक्षयत्वीराय नमसा विधेमते यच्छञ्चयोश्चमनुराय चेन्द्रादस्यामतमुद्रप्रणीतौ मानो महान्तमुतमानो भगवमानो क्षन्तमुतमानो क्षितं मानो ढेः मोदमानो प्रियामानस्तन्दोऽसुररीरिषः मानस्तोके तनये मानमाय शिमानो गोषुमानो श्रीरीरिषः
वीरामानो प्रभावितो धेनहविष्मन्तो नमसाविधेवते आरात्ये भवपूर्वशक्ते क्षयत्रीराय नमस्मे ते अस्तु रक्षाजनो अधिदेव भूषिताशर्म यच्छद्वर्हाः सुहिष्टङ्गत्तस्वैवानुरन्नभिर्महत्मुद्रम् विडादित्रे रुद्रस्तवानो यन्ते स्मतिमुरुसेनाः परिणो रुद्रस्य हेतिरुणत्परित्वेषस्य दुर्मतिरघायोः अवस्थिरा भगवन्ध्यस्तुष्वपीठस्थोकायतनयाय विनया ईढुष्टमशिवनमशिवो न सुमना भव अरणे वृक्षादिहन्निधाय पुंसानाचरविनाकविप्रदाभिः विगतविलोहित नमस्ते भगवः यास्ते सहस्रमेकयोऽस्मन्निवमन्ताः सहस्राणि सहस्रधाबाहो नवहेतयः सहस्राणि सहस्रशो ये भूम्याः तेषां सहस्रयोजने वधत्वानि धर्मसि अस्मिन् महत्ये तवे करिष्ये भवामि नीलग्रीवाश्रीगण्ठाः शर्माः क्षमाचराः नीलग्रीवाश्रीगण्ठा योगमुद्रामुपश्रिताः ये वृक्षेषु स्फुट्यला नीलग्रीवा विलोहिताः ये भूतानामधिपतयोऽभिषेकासक्तपत्निनः ये अन्येषु विभिन्नपात्रेषु पदोचनानि ये तथा प्रतिरक्षयैरभुतायभ्यः ये तीर्थानि प्रशस्ति सुखापुतोषङ्गिणः य एतावत्कश्च भूयापुंसश्च दिशो सुरावृतस्थिरे तेषां सहस्रयोजने भरद्वानि कर्मसि नमो श्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये द्वियेषां पुनः पातो दशदक्षिणा च प्रतीचेर्दशो दीचेर्दशोद्भास्तेभ्यो नमस्ते नो प्रयन्तते विष्णो यच्छनो तम्भोजिभ्येधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् योरुक्षीयमान्ताहारे यो अग्नौ यो अक्षीयवोषधीषु यो रुद्रो विश्वात्मनः तस्मै रुद्राय नमो अस्तु यस्मिषुस्सर्वायो विश्वस्य क्षेनिभेषस्य यश्वामहे सौपूर्णसाय रुद्रन्नमो भृत्येवमुसुगन्धस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेदेशजोऽयं शिवाभिमनुषणः एते सहस्रमैलं पाशां योगत्याय हन्तवे तान्यज्ञस्य मायया सर्वात्मयजामहे मृत्युवे स्वाहा मृत्युवे स्वाहा प्राणानां ग्रन्थिरसुत्रोमाविशान्तयः येनान्येनाव्याय स्वाहा नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवों मूर्छ में सूताच में पयश्च में रसश्च में घृतश्च में मधुश्च में सख्यश्च में समीरश्च में ऋषिश्च में वृष्टिश्च में जैत्रश्च मौद्भिद्यश्च में ऋश्च में राविश्च में पुष्टिश्च में विभुच में प्रभुच में बहुच में भूयश्च में पूर्णश्च में पूर्णश्च में क्षितिश्च में पूर्णमाश्च में मंच में क्षुच्च में बृहयश्च में विवाहाश्च में नाशाश्च में मुक्ताश्च में खल्वाश्च में गोधूमाश्च में मसलाश्च में प्रियंगमश्च में अश्माच में मृत्तिकाच में गिरियच में पर्वताच में सिकटाच में वनस्पतयच में हिरण्यच में यच्च में तमुश्च में श्यामंच में लोहंच में इच्च महापच में वीरुधश्च मौषधेश्च में दुष्टपच्यंच में ग्राम्याच में वशमारण्याच यज्ञेन कल्पन्ताम् भूतंच में भूतिश्च में वसुश्च में वसतिश्च में कर्मच में शुद्धिश्च में धच्च में हेमश्च में इदिश्च में कुतिश्च में अग्निश्च में इंद्रश्च में सोमश्च में इंद्रश्च में सविताश्च में इंद्रश्च में सरस्वतीश्च में इंद्रश्च में धाताच में इंद्रश्च में विष्णुश्च में इंद्रश्च में विष्णुश्च में इंद्रश्च में मरुतश्च में इंद्रश्च में विश्वेश्च में इंद्रश्च में पृथ्वीश्च में इंद्रश्च में अंतरिक्षश्च में इंद्रश्च में यौश्च में इंद्रश्च में तिरश्च में इंद्रश्च में मूर्धाच में इंद्रश्च में मुद्रावश्च में इंद्रश्च में अगुम सुष्ट में आश्विनश्च में प्रस्थानश्च में शुक्रश्च में मंथे च आग्नेयश्च में वैश्वेश्च में तेजग्राह्याश्च में ग्राह्यश्च में वैश्वेश्च में पद्याश्च में माहेन्द्रश्च महादित्यश्च में सावित्रश्च में धार्योजनश्च में इद्धवश्च में बर्हिश्च में वेदिश्च में धिष्टियाश्च में सुदश्च में नमसाश्च में रामाणश्च में स्वरवश्च में परवाश्च में दिशमणेश्च में द्रोणकलशश्च में वायुव्याश्च में भूतभुच्च में धार्यश्च में आग्नेयेन्द्रश्च में हविधाश्च में विभाश्च में
पुरोडाशालाश्च मे नटराश्च मे वपुधश्च मे स्वरागाश्च मे अग्निश्च मे धर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे विधिश्च मे द्यौश्च मे शक्वरी नकुलयोधिश्च मे यज्ञेश्च मे सामश्च मे सोमश्च मे दीक्षाश्च मे नभश्च मरुश्च मे भृगुश्च मे अहोरात्रोऽध्यापहन्तरेश्च मे गर्भाश्च मे वत्साश्च मे प्रेमिश्च मे देवीश्च मे विद्यवाश्च मे द्यौरीश्च मे विद्याश्च मे विवत्साश्च मे दुर्यवाश्च मे दुर्यौहीश्च मे मस्थवाश्च मे मस्थौहीश्च मे उक्षाश्च मे वशाश्च मे ऋषभश्च मे देहश्च मे देवश्च आयु यज्ञेन कल्पनां प्राणो यज्ञेन कल्पनां पाको यज्ञेन कल्पनां ज्ञानो यज्ञेन कल्पनां चक्षुः यज्ञेन कल्पनां विश्वो यज्ञेन कल्पनां मनो यज्ञेन कल्पनां वाक् यज्ञेन कल्पनां आत्मा यज्ञेन कल्पनां यज्ञो यज्ञेन कल्पनां एकादश मे षष्ठ मे पञ्चदश मे सप्तदश मे नवदश मे त्रयोदश नवदशच मे एकविंशतिश्च मे त्रयोविंशतिश्च सप्तविंशतिश्च मे नवविंशतिश्च मे एकविंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतुस्रश्च मे अष्टौश्च मे द्वादशश्च मे षोडशश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे त्रिविंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे द्वादशश्च चतुष्षष्टिश्च यदिश्च भुवनश्च भुवनश्चाधिपतिश्च इदानीं अहोर्मनुयज्ञने बृहस्पतिरुद्धामनांशं चतुष्टे देवासु उक्तवाचः पृथिवीमा धर्मामाहिंसे मधुमनिष्ये मधुमक्ष्यामि मधुमदिष्यामि मधुमने देवेभ्यो वाचमत्याचमे शुश्रूषेण्याम् यस्तस्मा देवाः शोभायै तरोर्मनन्तु ॐ शान्ति शान्ति शान्तिः धर्पयामि अभिवस्त्रा आद्वसनानुसारजनसुगा आस्वैमानः अभिजम्भा वर्तमेन हिरण्याकृष्ण वस्त्रं धर्पयामि घ्नोपवेदं ब्रह्ममत्रविजावचरसहनं वरस्तात् आयुष्मघ्नं ब्रह्मञ्च शुभ्रोज्यतुलहैज्ञं दक्षां धर्पयामि गन्धद्वारां गणेशिनीम् ईश्वरेकं धर्मभूतानां तामे होमक्लेशं श्रीगं धाम धारयामि आयनि देवरायणे दुर्वा महन्तु पुष्पिणेः तथास्तमण्डलेन समुद्रस्य गृहामि अलङ्कारान् रक्षां धर्पयामि नन्देश्वर देवताभ्यो नमः अक्षतैः पूजयामि पुष्पैः पूजयामि ॐ नन्देश्वराय नमः नमः हेमभूषणाय नमः विष्णुरूपिण्याय नमः पृथ्वीरूपिण्याय नमः निधिजाय नमः शिववाहनाय नमः भुलप्रियाय नमः चारुशृङ्गिने नमः आग्रे सर्वदेवानां भगवाग्रापयामि आग्रे सर्वदेवानां धूपं प्रतिष्ठां प्रत्यक्ष भगवाग्रापयामि हृदयादु अतंत्रासत्तैर्वहिंचामि अमृतमस्तु अमृतवस्तुनंसि नंदीश्वर देवताभ्यो नमः उत्तराधाभागं नारिकेलसहित कदलीफलसहित अधुमसहित शनकसहित काश्मीर फलसहित गुडोभारं निवेदयामि मध्ये मध्ये दुवानिं धर्पयामि अमृताधानं सूत्रमहं धर्पयामि हस्तकशोके सुधादिं धर्पयामि मनोन्मनाय नमः ताम्बूलं भूयवलयसगत्पुरेः नागवल्लेधरेन्द्र मुक्तात्मं समायुक्तं ताम्बूलं प्रतिष्ठां प्रत्यक्ष ताम्बूलं समर्पयामि ताम्बूलजन्नां त्रिपुणः आचमनीं समर्पयामि नीराजनम्
హర నమః పార్వతీపతే హర హర మహాదేవ జయ బోలో శంకర మహారాజ్ కి మాతా మహారాజ్ఞి కి హర నమః పార్వతీపతే హర హర మహాదేవ सहस्रः तमेव विद्वान्नवदेहमुदिनान्यस्पन्दायिना विद्यते सहस्रधरशं देवं विश्वाक्षं विशशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतःपरमानित्यं विश्वं नारायणं हरिं विश्वमेघेयं मुदितुदेवने नारायणं महाज्ञेयं विश्वात्मानं मरायणं नारायणपुरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मदत्तं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणः सर्वं ह्याप्य नारायणस्ततः अनन्तमव्यं कविकं समुद्रेऽन्तं विश्वशम्भवं आत्मकोशप्रतीकासमृतभ्याप्यदोमुखम् अधोनिष्ठाप्तस्यान्धेनाभ्यां प्रतिष्ठते ज्वालमालाकुलं भाति विश्वस्यादनं महतु सन्ततकम्बस्थलं भत्याकोशसन्निभं तस्यान्धे शुशुरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चर्विश्वतोमुखः शोग्रवग्रवन्दिष्टनार्वजकविः त्रयगोर्धनश्चायेनस्मै स्तुतन्तः सन्तावैहं देहमापादनमस्तकः तस्य मदन्यो अर्धा व्यवस्थितः नीलतो यस्मज्जस्तादुद्भल्लेके भास्कर नीवारशोकमन्दिवीताभास्तुस्तुनोभव तस्यास्कायामध्ये भगवान् तत्रं हास्यं स्वन्तः సుప్రీత సుప్రసన్న వరదా భవతు. నమస్కారం చేసుకొని చెప్పండి. అపరాధ సహస్రాని క్రియంతే అహర్నిశం మయా దాసోయం ఇతి మాం మత్వ క్షమస్వ నందీశ్వర సర్వ అపరాధాన్ క్షమ్యతాం మాం రక్షంతు మమ సహ కుటుంబానాం రక్షంతు. నమస్కారం చేసుకొని ఇందాకట్లాగా ఎవరి గోత్రము పేర్లు వాళ్ళు చెప్పుకొని చక్కగా